श्री शिवमहिम्नस्तोत्रम्। महिम्नः पारन्ते परमविदुषो यद्यसदृशी। महिम्नः पारन्ते परमविदुषो यद्यसदृशी। स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः। स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः। अथावाच्यः सर्वः स्वमतिपरिणामावधिगृणन्। अथावाच्यः सर्वः स्वमतिपरिणामावधिगृणन्। ममाप्येष स्तोत्रे हरनिरपवादः परिकरः। ममाप्येष स्तोत्रे हरनिरपवादः परिकरः। अतीतः पन्थानं तव च महिमा वाङ्मनसयोः। अतीतः पन्थानं तव च महिमा वाङ्मनसयोः। अतद्व्यावृत्त्यायै चकितमभिधत्ते श्रुतिरपि। अतद्व्यावृत्त्यायै चकितमभिधत्ते श्रुतिरपि। स कस्य स्तोतव्यः कतिविधगुणः कस्य विषयः। स कस्य स्तोतव्यः कतिविधगुणः कस्य विषयः। पदे त्वर्वाचीने पतति न मनः कस्य न वचः। पदे त्वर्वाचीने पतति न मनः कस्य न वचः। मधुस्फीता वाचः परममृतं निर्मितवतः। मधुस्फीता वाचः परममृतं निर्मितवतः। तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदम्। तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदम्। मम त्वेतां वाणीं गुणकथनपुण्येन भवतः। मम त्वेतां वाणीं गुणकथनपुण्येन भवतः। पुनामीत्यर्थेऽस्मिन् पुरमथनबुद्धिर्व्यवसिता। पुनामीत्यर्थेऽस्मिन् पुरमथनबुद्धिर्व्यवसिता। तवैश्वर्यं यत्तज्जगदुदयरक्षाप्रलयकृत्। तवैश्वर्यं यत्तज्जगदुदयरक्षाप्रलयकृत्। त्रयी वस्तु व्यस्तन्तिसृषु गुणभिन्नासु तनुषु। त्रयी वस्तु व्यस्तन्तिसृषु गुणभिन्नासु तनुषु। अभव्यानामस्मिन् वरदरमणीयामरमणीम्। अभव्यानामस्मिन् वरदरमणीयामरमणीम्। विहन्तुं व्याक्रोशिं विदधत इहैके जडधियः। विहन्तुं व्याक्रोशिं विदधत इहैके जडधियः। किमिह किङ्कायः स खलु किमुपायस्त्रिभुवनम्। किमिह किङ्कायः स खलु किमुपायस्त्रिभुवनम्। किमाधारो धाता सृजति किमुपादान इति च। किमाधारो धाता सृजति किमुपादान इति च। अतर्क्यैश्वर्ये त्वय्यनवसरदुःस्थो हतधियः। अतर्क्यैश्वर्ये त्वय्यनवसरदुःस्थो हतधियः। कुतर्कोऽयं कांश्चित् मुखरयति मोहाय जगतः। कुतर्कोऽयं कांश्चित् मुखरयति मोहाय जगतः। अजन्मानो लोकः किमवयववन्तोऽपि जगताम्। अजन्मानो लोकः किमवयववन्तोऽपि जगताम्। अधिष्ठातारं किं भवविधिरनादृत्य भवति। अधिष्ठातारं किं भवविधिरनादृत्य भवति। अनीशो वा कुर्याद्भुवनजनने कः परिकरो। अनीशो वा कुर्याद्भुवनजनने कः परिकरो। यतो मन्दास्त्वां प्रत्यमरवरसंशेरत इमे। यतो मन्दास्त्वां प्रत्यमरवरसंशेरत इमे। त्रयी साङ्ख्यं योगः पशुपतिमतं वैष्णवमिति। त्रयी साङ्ख्यं योगः पशुपतिमतं वैष्णवमिति। प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च। प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च। रुचीनां वैचित्र्यादृजुकुटिलनानापथजुषां। रुचीनां वैचित्र्यादृजुकुटिलनानापथजुषां। नृणामेको गम्यस्त्वमसि पयसामर्णव इव। नृणामेको गम्यस्त्वमसि पयसामर्णव इव। महोक्षखट्वाङ्गं परशुरजिनं भस्मफणिनः। महोक्षखट्वाङ्गं परशुरजिनं भस्मफणिनः। कपालं चेति यत् तव वरद तन्त्रोपकरणम्। कपालं चेति यत् तव वरद तन्त्रोपकरणम्। सुरास्तान्तां वृद्धिं दधति तु भवद्भ्रूप्रणिहितां। सुरास्तान्तां वृद्धिं दधति तु भवद्भ्रूप्रणिहितां। नहि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति। नहि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति। ध्रुवं कश्चित् सर्वं सकलमपरस्त्वद्ध्रुवमिदम्। ध्रुवं कश्चित् सर्वं सकलमपरस्त्वद्ध्रुवमिदम्। परो ध्रौव्याध्रौव्ये जगति गदति व्यस्तविषये। परो ध्रौव्याध्रौव्ये जगति गदति व्यस्तविषये। समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव। समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव। स्तुवन् जिह्वे त्वां न खलु ननु धृष्टा मुखरता। स्तुवन् जिह्वे त्वां न खलु ननु धृष्टा मुखरता। तवैश्वर्यं यत्नाद् यदुपरि विरिञ्चिर्हरिरधः। तवैश्वर्यं यत्नाद् यदुपरि विरिञ्चिर्हरिरधः। परिच्छेतुं याता वनलमनलस्कन्धवपुषः। परिच्छेतुं याता वनलमनलस्कन्धवपुषः। ततो भक्तिश्रद्धाभरगुरुगृणद्भ्यां गिरिशयत्। ततो भक्तिश्रद्धाभरगुरुगृणद्भ्यां गिरिशयत्। स्वयन्तस्थे ताभ्यां तव किमनुवृत्तिर्न फलति। स्वयन्तस्थे ताभ्यां तव किमनुवृत्तिर्न फलति। अयत्नादासाद्य त्रिभुवनमवैरव्यतिकरन्। अयत्नादासाद्य त्रिभुवनमवैरव्यतिकरन्। दशास्यो यद्बाहू नभृतरणकण्डूपरवशान्। दशास्यो यद्बाहू नभृतरणकण्डूपरवशान्। शिरःपद्मश्रेणीरचितचरणाम्भोरुहबलेः। शिरःपद्मश्रेणीरचितचरणाम्भोरुहबलेः। स्थिरायास्त्वद्भक्तेस्त्रिपुरहरविस्फूर्जितमिदम्। स्थिरायास्त्वद्भक्ते शक्तेस्त्रिपुरहर विस्फूर्जितमिदम् अमुष्यत्वत्सेवा समधिगतसारं भुजवनम् अमुष्यत्वत्सेवा समधिगतसारं भुजवनम् बलात् कैलासेऽपि त्वदधिवसतौ विक्रमयतः बलात् कैलासेऽपि त्वदधिवसतौ विक्रमयतः अलभ्या पातालेऽप्यलसचलिताङ्गुष्ठशिरसि अलभ्या पातालेऽप्यलसचलिताङ्गुष्ठशिरसि प्रतिष्ठा त्वय्यासीद्ध्रुवमुपचितो मुह्यति खलः प्रतिष्ठा त्वय्यासीद्ध्रुवमुपचितो मुह्यति खलः यदृद्धिं सुत्राम्णो वरद परमोच्चैरपि सतीं यदृद्धिं सुत्राम्णो वरद परमोच्चैरपि सतीं अधश्चक्रे बाणः परिजनविधेयत्रिभुवनः अधश्चक्रे बाणः परिजनविधेयत्रिभुवनः न तच्चित्रं तस्मिन् वरिवसितरि त्वच्चरणयोः न तच्चित्रं तस्मिन् वरिवसितरि त्वच्चरणयोः न कस्याप्युन्नत्यै भवति शिरसस्त्वय्यवनति न कस्याप्युन्नत्यै भवति शिरसस्त्वय्यवनति अकाण्डब्रह्माण्डक्षयचकितदेवासुरकृपा अकाण्डब्रह्माण्डक्षयचकितदेवासुरकृपा विधेयस्यासीद्यस्त्रिनयनविशंसंहृतवतः विधेयस्यासीद्यस्त्रिनयनविशंसंहृतवतः सकल्माषकण्ठे तव न कुरुते न श्रियमहो सकल्माषकण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवनभयभङ्गौ व्यसनिनः विकारोऽपि श्लाघ्यो भुवनभयभङ्गौ व्यसनिनः असिद्धार्था नैव क्वचिदपि सदेवासुरनरे असिद्धार्था नैव क्वचिदपि सदेवासुरनरे निवर्तन्ते नित्यं जगति जयिनो यस्य विशिखाः निवर्तन्ते नित्यं जगति जयिनो यस्य विशिखाः सपश्यन्नीशत्वामितरसुरसाधारणमभूत् सपश्यन्नीशत्वामितरसुरसाधारणमभूत् स्मरः स्मर्तव्यात्मा न हि वशिषुपथ्यः परिभवः स्मरः स्मर्तव्यात्मा न हि वशिषुपथ्यः परिभवः महीपादाघाताद् व्रजति सहसा संशयपदम् महीपादाघाताद् व्रजति सहसा संशयपदम् पदं विष्णोर्भ्राम्यद्भुजपरिघरुग्णग्रहगणम् पदं विष्णोर्भ्राम्यद्भुजपरिघरुग्णग्रहगणम् मुहुर्द्रौर्द्रौस्थं यात्यनिभृतजटा ताडिततटा मुहुर्द्रौर्द्रौस्थं यात्यनिभृतजटा ताडिततटा जगद्रक्षायै त्वं नटसि ननु वामैव विभुता जगद्रक्षायै त्वं नटसि ननु वामैव विभुता वियद्व्यापी तारागणगुणितफेनोद्गमरुचिः वियद्व्यापी तारागणगुणितफेनोद्गमरुचिः प्रवाहो वारां यः पृषतलघुदृष्टः शिरसि ते प्रवाहो वारां यः। पृषतलघुदृष्टः शिरसि ते। जगद्वीपाकारं जलधिवलयन्तेन कृतमिति। जगद्वीपाकारं जलधिवलयन्तेन कृतमिति। अनेनैवोन्नेयं धृतमहिमदिव्यं तव वपुः। अनेनैवोन्नेयं धृतमहिमदिव्यं तव वपुः। रथक्षोणीयन्ता शतधृतिरगेन्द्रो धनुरथो। रथक्षोणीयन्ता शतधृतिरगेन्द्रो धनुरथो। रथाङ्गे चन्द्रार्कौ रथचरणपाणिः शर इति। रथाङ्गे चन्द्रार्कौ रथचरणपाणिः शर इति। दिधक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधिः। दिधक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधिः। विधेयैः क्रीडन्त्यो न खलु परतन्त्राः प्रबुधियः। विधेयैः क्रीडन्त्यो न खलु परतन्त्राः प्रबुधियः। हरिस्ते साहस्रं कमलबलिमाधाय पदयोः। हरिस्ते साहस्रं कमलबलिमाधाय पदयोः। यदेकोने तस्मिन् निजमुदहरन्नेत्रकमलम्। यदेकोने तस्मिन् निजमुदहरन्नेत्रकमलम्। गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषः। गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषः। त्रयाणां रक्षायै त्रिपुरहरजागर्ति जगताम्। त्रयाणां रक्षायै त्रिपुरहरजागर्ति जगताम्। क्रतौ सुप्ते जाग्रत् त्वमसि फलयोगे क्रतुमताम्। क्रतौ सुप्ते जाग्रत् त्वमसि फलयोगे क्रतुमताम्। क्व कर्म प्रध्वस्तं फलति पुरुषाराधनमृते। क्व कर्म प्रध्वस्तं फलति पुरुषाराधनमृते। अतस्त्वां सम्प्रेक्ष्य क्रतुषु फलदानप्रतिभुवं। अतस्त्वां सम्प्रेक्ष्य क्रतुषु फलदानप्रतिभुवं। श्रुतौ श्रद्धां बद्ध्वा दृढपरिकरः कर्मसु जनः। श्रुतौ श्रद्धां बद्ध्वा दृढपरिकरः कर्मसु जनः। क्रियादक्षो दक्षः क्रतुपतिरधीशस्तनुभृताम्। क्रियादक्षो दक्षः क्रतुपतिरधीशस्तनुभृताम्। ऋषीणामार्त्विज्यं शरणदसदस्याः सुरगणाः। ऋषीणामार्त्विज्यं शरणदसदस्याः सुरगणाः। क्रतुभ्रंशस्त्वत्तः क्रतुफलविधानौ व्यसनिनः। क्रतुभ्रंशस्त्वत्तः क्रतुफलविधानौ व्यसनिनः। ध्रुवं कर्तुः श्रद्धा विधुरमभिचाराय हि मखाः। ध्रुवं कर्तुः श्रद्धा विधुरमभिचाराय हि मखाः। प्रजानाथन्नाथ प्रसभमभिकं स्वां दुहितरं। प्रजानाथन्नाथ प्रसभमभिकं स्वां दुहितरं। गतं रोहिद्भूतां रिरमयिषु मृष्यस्य वपुषा। गतं रोहिद्भूतां रिरमयिषु मृष्यस्य वपुषा। धनुष्पाणेर्यातं दिवमपि सपत्राकृतममुन्। धनुष्पाणेर्यातं दिवमपि सपत्राकृतममुन्। त्रसन्तन्तेऽद्यापि त्यजति न मृगौ व्याधरभसः। त्रसन्तन्तेऽद्यापि त्यजति न मृगौ व्याधरभसः। स्वलावण्याशंसाधृतधनुषमह्नाय तृणवत्। स्वलावण्याशंसाधृतधनुषमह्नाय तृणवत्। पुरप्लुष्टं दृष्ट्वा पुरमथनपुष्पायुधमपि। पुरप्लुष्टं दृष्ट्वा पुरमथनपुष्पायुधमपि। यदि स्त्रैणं देवी यमनिरतदेहार्धघटनात्। यदि स्त्रैणं देवी यमनिरतदेहार्धघटनात्। अवैति त्वामद्धा बत वरदमुग्धा युवतयः। अवैति त्वामद्धा बत वरदमुग्धा युवतयः। श्मशानेष्वा क्रीडा स्मरहरपिशाचाः सहचराः। श्मशानेष्वा क्रीडा स्मरहरपिशाचाः सहचराः। चिताभस्मालेपः स्रगपि नृकरोटिपरिकरः। चिताभस्मालेपः स्रगपि नृकरोटिपरिकरः। अमङ्गल्यं शीलं तव भवतु नामैवमखिलम्। अमङ्गल्यं शीलं तव भवतु नामैवमखिलम्। तथापि स्मर्तॄणां वरद परमं मङ्गलमसि। तथापि स्मर्तॄणां वरद परमं मङ्गलमसि। मनः प्रत्यक्चित्ते सविधमविधायात्तमरुतः। मनः प्रत्यक्चित्ते सविधमविधायात्तमरुतः। प्रहृष्यद्रोमाणः प्रमदसलिलोत्सङ्गतिदृशः। प्रहृष्यद्रोमाणः प्रमदसलिलोत्सङ्गतिदृशः। यदा लोक्याह्लादं रुध इव निमज्जामृतमये। यदा लोक्याह्लादं रुध इव निमज्जामृतमये। दधत्यन्तस्तत्त्वं किमपि यमिनस्तत् किल भवान्। दधत्यन्तस्तत्त्वं किमपि यमिनस्तत् किल भवान्। त्वमर्कस्त्वं सोमस्त्वमसि पवनस्त्वं हुतवः। त्वमर्कस्त्वं सोमस्त्वमसि पवनस्त्वं हुतवः। त्वमापस्त्वं व्योम त्वमुधरणिरात्मा त्वमिति च। त्वमापस्त्वं व्योम त्वमुधरणिरात्मा त्वमिति च। परिच्छिन्नामेवं त्वयि परिणता बिभ्रति गिरन्। परिच्छिन्नामेवं त्वयि परिणता बिभ्रति गिरन्। न विद्मस्तत्तत्त्वं वयमिह तु यत्त्वं न भवसि। न विद्मस्तत्तत्त्वं वयमिह तु यत्त्वं न भवसि। त्रयीं तिस्रो वृत्तिस्त्रिभुवनमथो त्रीनपि सुरान्। त्रयीं तिस्रो वृत्तिस्त्रिभुवनमथो त्रीनपि सुरान्। अकाराद्यैर्वर्णैस्त्रिभिरभिदधत्तीर्णविकृति। अकाराद्यैर्वर्णैस्त्रिभिरभिदधत्तीर्णविकृति। तुरीयन्ते धाम ध्वनिभिरवरुन्धानमणुभिः। तुरीयन्ते धाम ध्वनिभिरवरुन्धानमणुभिः। समस्तं व्यस्तं त्वां शरणदगृणात्योमिति पदम्। समस्तं व्यस्तं त्वां शरणदगृणात्योमिति पदम्। भवः शर्वो रुद्रः पशुपतिरथोग्रः सह महान्। भवः शर्वो रुद्रः पशुपतिरथोग्रः सह महान्। तथा भीमेशानाविति यदभिधानाष्टकमिदम्। तथा भीमेशानाविति यदभिधानाष्टकमिदम्। अमुष्मिन् प्रत्येकं प्रविचरति देवश्रुतिरपि। अमुष्मिन् प्रत्येकं प्रविचरति देवश्रुतिरपि। प्रियायास्मै धाम्ने प्रणिहितनमस्योऽस्मि भवते। प्रियायास्मै धाम्ने प्रणिहितनमस्योऽस्मि भवते। नमो नेदिष्ठाय प्रियदवदविष्ठाय च नमो। नमो नेदिष्ठाय प्रियदवदविष्ठाय च नमो। नमक्षोदिष्ठाय स्मरहरमहिष्ठाय च नमः। नमक्षोदिष्ठाय स्मरहरमहिष्ठाय च नमः। नमो वर्षिष्ठाय त्रिनयनयविष्ठाय च नमो। नमो वर्षिष्ठाय त्रिनयनयविष्ठाय च नमो। नमः सर्वस्मै ते तदिदमति सर्वाय च नमः। नमः सर्वस्मै ते तदिदमति सर्वाय च नमः। बहुलरजसे विश्वोत्पत्तौ भवाय नमो नमः। बहुलरजसे विश्वोत्पत्तौ भवाय नमो नमः। प्रबलतमसे तत्संहारे हराय नमो नमः। प्रबलतमसे तत्संहारे हराय नमो नमः। जनसुखकृते सत्वोद्रिक्तौ मृडाय नमो नमः। जनसुखकृते सत्वोद्रिक्तौ मृडाय नमो नमः। प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः। प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः। कृशपरिणति चेतः क्लेशवशं क्वचेदं। कृशपरिणति चेतः क्लेशवशं क्वचेदं। क्व च तव गुणसीमोल्लङ्घिनी शश्वद्वृद्धिः। क्व च तव गुणसीमोल्लङ्घिनी शश्वद्वृद्धिः। इति चकितममन्दीकृत्य मां भक्तिराधाद्। इति चकितममन्दीकृत्य मां भक्तिराधाद्। वरदचरणयोस्ते वाक्यपुष्पोपहारम्। वरदचरणयोस्ते वाक्यपुष्पोपहारम्। असितगिरिसमं स्यात् कज्जलं सिन्धुपात्रे। असितगिरिसमं स्यात् कज्जलं सिन्धुपात्रे। सुरतरुवरशाखा लेखनी पत्रमुर्वी। सुरतरुवरशाखा लेखनी पत्रमुर्वी। लिखति यदि गृहीत्वा शारदा सर्वकालं। लिखति यदि गृहीत्वा शारदा सर्वकालं। तदपि तव गुणानामीश पारं न याति। तदपि तव गुणानामीश पारं न याति। असुरसुरमुनीन्द्रैरर्चितस्येन्दुमौलेः। असुरसुरमुनीन्द्रैरर्चितस्येन्दुमौलेः। ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य। ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य। सकलगणवरिष्ठः पुष्पदन्ताभिधानः। सकलगणवरिष्ठः पुष्पदन्ताभिधानः। रुचिरमलघुवृत्तैः स्तोत्रमेतच्चकार। रुचिरमलघुवृत्तैः स्तोत्रमेतच्चकार। अहरहरनवद्यन्धूर्जटेः स्तोत्रमेतत्। अहरहरनवद्यन्धूर्जटेः। स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमान् यः। पठति परमभक्त्या शुद्धचित्तः पुमान् यः। स भवति शिवलोके रुद्रतुल्यस्तथात्र। स भवति शिवलोके रुद्रतुल्यस्तथात्र। प्रचुरतरधनायुः पुत्रवान् कीर्तिमांश्च। प्रचुरतरधनायुः पुत्रवान् कीर्तिमांश्च। महेशान्नापरो देवो महिम्नो नापरा स्तुतिः। महेशान्नापरो देवो महिम्नो नापरा स्तुतिः। अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरोः परम्। अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरोः परम्। दीक्षादानं तपस्तीर्थं ज्ञानं यागादिकाः क्रियः। दीक्षादानं तपस्तीर्थं ज्ञानं यागादिकाः क्रियः। महिम्नस्तव पाठस्य कलान्नार्हन्ति षोडशीम्। महिम्नस्तव पाठस्य कलान्नार्हन्ति षोडशीम्। कुसुमदशननामा सर्वगन्धर्वराजः। कुसुमदशननामा सर्वगन्धर्वराजः। शशिधरवरमौलेर्देवदेवस्य दासः। शशिधरवरमौलेर्देवदेवस्य दासः। स खलु निजमहिम्नो भ्रष्ट एवास्य रोषात्। स खलु निजमहिम्नो भ्रष्ट एवास्य रोषात्। स्तवनमिदमकार्षीद् दिव्यदिव्यं महिम्नः। स्तवनमिदमकार्षीद् दिव्यदिव्यं महिम्नः। सुरगुरुमभिपूज्यं स्वर्गमोक्षैकहेतुं। सुरगुरुमभिपूज्यं स्वर्गमोक्षैकहेतुं। पठति यदि मनुष्यः प्राञ्जलिर्नान्यचेताः। पठति यदि मनुष्यः प्राञ्जलिर्नान्यचेताः। व्रजति शिवसमीपं किन्नरैः स्तूयमानः। व्रजति शिवसमीपं किन्नरैः स्तूयमानः। स्तवनमिदममोघं पुष्पदन्तः प्रणीतम्। स्तवनमिदममोघं पुष्पदन्तः प्रणीतम्। आसमाप्तमिदं स्तोत्रं पुण्यं गन्धर्वभाषितम्। आसमाप्तमिदं स्तोत्रं पुण्यं गन्धर्वभाषितम्। अनौपम्यं मनोहारी सर्वमीश्वरवर्णनम्। अनौपम्यं मनोहारी सर्वमीश्वरवर्णनम्। इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयोः। इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयोः। अर्पिता तेन देवेशः प्रीयतां मे सदा शिवः। अर्पिता तेन देवेशः प्रीयतां मे सदा शिवः। तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर। तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर। यादृशोऽसि महादेव तादृशाय नमो नमः। यादृशोऽसि महादेव तादृशाय नमो नमः। एककालं द्विकालं वा त्रिकालं यः पठेन्नरः। एककालं द्विकालं वा त्रिकालं यः पठेन्नरः। सर्वपापविनिर्मुक्तः शिवलोके महीयते। सर्वपापविनिर्मुक्तः शिवलोके महीयते। श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन। श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन। स्तोत्रेण किल्बिषहरेण हरप्रियेण। स्तोत्रेण किल्बिषहरेण हरप्रियेण। कण्ठस्थितेन पठितेन समाहितेन। कण्ठस्थितेन पठितेन समाहितेन। सुप्रीणितो भवति भूतपतिर्महेशः। सुप्रीणितो भवति भूतपतिर्महेशः। इति श्रीपुष्पदन्तविरचितं शिवमहिम्नस्तोत्रं सम्पूर्णम्। इति श्रीपुष्पदन्तविरचितं शिवमहिम्नस्तोत्रं सम्पूर्णम्।